जय श्री शनिदेव। प्रिय भक्तों, आज हम जिस मंत्र को सुनने जा रहे हैं वो सिर्फ एक मंत्र नहीं है, बल्कि भगवान शनिदेव की वो पावन शक्ति है जो हमारे जीवन की सारी मुश्किलों को पल भर में आसान कर सकती है। शनिदेव को अक्सर लोग डरते हैं, लेकिन सच्चाई ये है कि अगर आप अपना काम मेहनत से करते हैं, ईमानदारी से करते हैं, तो शनिदेव आपका कभी भी बुरा नहीं करते हैं, बल्कि वो आपके जीवन में धन, सुख और शांति का नया रास्ता खोलते हैं। अगर आप हर शनिवार को शनिदेव के मंत्र का जाप करें तो आपके जीवन की सारी अड़चनें धीरे धीरे दूर होने लगती है। काम में बरकत आती है, रुका हुआ पैसा मिलने लगता है और जीवन में एक नई ऊर्जा आने लगती है। मैं आपको एक छोटा सा किस्सा सुनाती हूँ। राम नाम का एक सीधा साधा दुकानदार था। कई महीनों से उसका धंधा बिल्कुल नहीं चल रहा था। घर के हालात भी बहुत खराब थे। एक दिन किसी संत ने उसे यही मंत्र बताया और कहा, बेटे, अगर तुम हर शनिवार शनिदेव के इस मंत्र का जाप करोगे और शनिदेव को सरसों का तेल चढ़ाओगे और अपना काम मन लगा कर करोगे तो शनिदेव की आप पर कृपा बनेगी और तुम्हारे सब दुख दूर हो जाएंगे। राम ने वैसा ही किया जैसा संत ने कहा था। कुछ हफ्तों में ही राम की दुकान चलने लगी, ग्राहक बढ़ने लगे, उसकी उधारी चुक गई और आज वो अपने गांव का एक बहुत ही धनवान व्यक्ति बन गया है। राम कहता है, मैंने तो सिर्फ मेहनत की थी, बाकी सब तो शनिदेव का ही आशीर्वाद है। तो दोस्तों, अगर आप भी चाहते हैं कि आपके जीवन में शांति हो, धन की कमी दूर हो और हर काम में बरकत हो, आज हम जिस मंत्र को आपको बताने जा रहे हैं उस मंत्र का हर शनिवार पूरे श्रद्धा भाव से 108 बार के लिए जाप कीजिए। दोस्तों, अगर आपने अभी तक हमारी वीडियो को लाइक नहीं किया है तो दिल से एक लाइक कीजिए, कमेंट बॉक्स में जय श्री शनिदेव जरूर लिखिए और हमारे चैनल को सब्सक्राइब करना ना भूलिए। तो आइए शुरू करते हैं शनिदेव के इस चमत्कारी मंत्र का जाप। ॐ नीलाञ्जनं क्षमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं क्षमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं क्षमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं क्षमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं क्षमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं क्षमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं क्षमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं क्षमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं। छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं। छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं। छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं। छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं। छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं। छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं। छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं। छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं। छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं। छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं। छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं। छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं। छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं। छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं। छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं शमाभाषं रविपुत्रं यमाग्रजं। छायामार्तण्डशम्भुतं तं नमामि शनैश्चरम्।